शयगदन्तस्य कपिलो गजकर्णिकालम्बोदरस्य विकटो विघ्नराजो गणाधिपा धूमकेतुर्गणदीक्षो धूमकलशस्मके विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्म मध्ये मातु गणाश्रितः कुक्षोतो सागरः सर्वे सप्तद्विभावसुन्दरा ऋग्वेदो सामवेदो अधर्वणः अन्यशैताः सर्वे कलशाम्बुसमाश्रितः आयन्तु कलशपूजार्थं दुरितक्षयकारका श्री महागणाधिपतये नमः। ओम शुभे शुभे शुभने मंगले मूर्ति आद्या ब्राह्मणः द्वितीय प्रार्थे श्वेतवराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम पादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिग्भागे श्रीशैलस्य वायव्य प्रदेशे कृष्णा गोदावर्योर्मध्य प्रदेशे समस्त ब्राह्मण गुरुहरि चरणसन्निधौ प्रभवादि सृष्टि संवत्सराणां विश्वावसु नाम संवत्सरे दक्षिणायने वर्ष ऋतौ भाद्रपद मासे शुक्लपक्षे पंचम्यां वासरः वासरस्तु बृहस्पति वासरे स्वाति नक्षत्र युक्तां शुभवासरे शुभ नक्षत्रे शुभयोगे शुभकर्णे एवं विशेष विशिष्टायां शुभदौ श्रीमान शिवदः गोत्रोद्भवस्य झटावत् गोत्रोद्भवस्य यजमानस्य ब्राह्मणी नामधेयस्य तस्य धर्मपत्नी तत्पुत्रस्य रघु नामधेयस्य तस्य धर्मपत्नी राधा नामधेयस्य सिद्धो नामधेयस्य श्रावणी नामधेयस्य संदीप नामधेयस्य निजम नामधेयस्य सहकुटुम्बाणां धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं वर्षे वर्षे प्रयुक्त महागणपति पूजा कल्पोक्त वेदोक्त प्रकारेण यावश्चक्ति ध्यान आवाहनादि षोडशोपचार पूजांच अहं करिष्ये। ओम अपवित्र पवित्रो वा सर्वावस्थांगतोऽपि वा ओम कलशस्मके विष्णुकण्ठे ऋतसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातुगणाश्रितः कुक्षोतो सागरः सर्वे सप्तद्विभावसुन्दरा ऋग्वेदो यजुर्वेदो सामवेदो अधर्वणः अंगशयिताः सर्वे कलशान् समाश्रितः आयान्त कलश पूजार्थं दुरितक्षयकारक श्री महागणाधिपतये नमः। महागणाधिदेवताभ्यो नमः। सुप्रियतो सुप्रसन्नो वरदो भवतु। सुमुखश्चेकदन्तश्च कपिलो गजकर्णिका लम्बोदरश्च विकटो विघ्नराजो गणाधिपा धूमकेतुर्गणध्यक्षो बालचन्द्रो गजाननः हेरम्बस्कान्तपुरुषो षोडशैतानि नामानि यत्पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। श्री महागणाधिपतये नमः। अद्य नक्षत्रेष्ठुंडो ओम स्कंदाय नमः। ओम स्कंदाय नमः। ओम गुहाय नमः। ओम षण्मुखाय नमः। ओम पाणेत्रसुताय नमः। ओम दिशण्नेत्राय नमः। ओम विशताश प्रभंजनाय नमः। ओम तारकासुरसंहारिणे नमः। ओम रक्षोबलविवर्धाय नमः। ओम मत्ताय नमः। ओम प्रमत्ताय नमः। ओम उन्मत्ताय नमः। ओम सुरसैन्य सुरक्षकाय नमः। ओम देवसेनपतये नमः। ओम प्रभवे नमः। ओम पिंगळाय नमः। ओम कृत्तिकासुनवे नमः। ओम शिविवाहनाय नमः। ओम प्राज्ञाय नमः। ओम दिषड्भुजाय नमः। ओम कृपालवे नमः। ओम भक्तवत्सलाय नमः। ओम उमासुताय नमः। ओम शक्तिधराय नमः। ओम कुमाराय नमः। ओम क्रौंचधारणाय नमः। ओम विशाखाय नमः। ओम शंकरात्मजाय नमः। ओम विश्वयोनिने नमः। ओम अमेयात्मने नमः। ओम तेजोनिधये नमः। ओम अनामायाय नमः। ओम परमेश्वराय नमः। ओम परब्रह्मणे नमः। ओम वेदगर्भाय नमः। ओम विराट्सुताय नमः। ओम पुलिन्दकस्य भक्त्रे नमः। ओम महासारस्वतमुताय नमः। ओम अश्रिताग्रदात्रे नमः। नमः। ओम चौराग्नाय नमः। ओम रोगनाशनाय नमः। ओम अक्षयफलप्रदाय नमः। ओम श्री महागणपति कम कर लंबोदरश्च विकटो विघ्नराजो धूमकेतुर्गणध्यक्षं से अंदर समनः मोरा नीस नहीं खाना। ओम भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येम खाना नहीं उड़ा खाना तो गणेश पाड़ा जिताना पश्येम देवहितं यदायुः स्वस्ति नो इंद्रो वृद्धश्रवाः स्वस्ति नो पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं
कृतं वच्मे सत्यं वच्मे अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचारमविशिष्टम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोत्तरात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमत्वजं ब्रह्ममयः त्वं सच्चिदानन्दादिदिवसे त्वं प्रत्यक्षं ब्रह्मासे त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठते सर्वं जगदिदं तैलमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो नमः त्वं चत्वारि वाक्पधाने त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारास्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रत्वम् इन्द्रत्वम् अग्नित्वं वायुत्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादीं पूर्वमुच्चार्य गणादीं तदनन्तरम् अनुस्वारपरतरम् अर्धेन्दुरसितं तारेण रुद्धम् एतत्त्वमनस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तमरूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकर्षिः ऋषुगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं पतञ्चव्रतं हस्तैर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तपाशसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमुच्चितम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परं देवतासु प्रियतोषु प्रसन्नो वरदो भवतो महाकाली महालक्ष्मी महासरस्वती देवतासु प्रियतोषु प्रसन्नो वरदो भवतो ఐకిలేసి దేవుని చిక్కరి పసుపు గంధం చిక్కరి పసుపు కుంకుమాక్షింతలేసి దేవుని మీద మంచిగా ఐకిలే ఫస్ట్ నీ అది చిక్కరి కొన్ని ఇంచిన ఓం आपो इष्टमय उपवहातान् ऊर्जाददाचनः महेर्ण्याचिक्षेयोऽस्यपतमोर्धः तस्य भाजेतेन शरीरं आपो इष्टमय उपवहातान् ऊर्जाददाचनः महेर्ण्याचिक्षे योपस्यपतमोर्धः तस्य भाजेतेन शरीरमातरः तस्मार्गमामो यस्य क्षिया जन्मदाचनः आपोजनयताचनः देवतासु प्रियतोषु प्रसन्नो वरदो भवतो ओम आयनयते परायणे दुर्वा रोहन्त पुष्पणि हाद्राच पुण्डरीकाणि समुद्रस्य गृहे हिमे महागणपदेवताभ्यो नमः सुप्रियतोषु प्रसन्नो वरदो भवतु ओ महागणदेवत చెప్పు వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురుమే దేవ సర్వ కార్యేషు సర్వదా శ్రీ మహా గణాధి పదయే నమః దేవదాసు ప్రియతోస్ ప్రసన్నో వరదో భవతో అగరబత్తి ఇచ్చిన ओम धूरसि धूर्वं धूर्वान्तं धूर्वतं यो स्वान् धूर्वते त्वं धूर्वयं वयं धूर्वामः दारंगट्न ఎవరు రాలే వాళ్ళందరూ తీసుకో అందరూ కట్టుకో ఏ అత కాకిందర్ ఏ లోకేష్ సిద్ధు కాకిందర్ ओम धूपं वनस्पतिरोद्भूतो गन्धाढ्यकुन्दवस्तममाग्रे सर्वदेवानां धूपोऽयं प्रतिष्ठतां धूपमाग्रापयामि दीपं दर्शयामि धूपमाग्रापयामि ग्लास కొబ్బరికాయ పంచామృతమైన స్వామి పంచామృతం కలిపిరా కలిపితేనేమో సరిపోయి లేకపోతే గిన్నె ఇచ్చేసారు ఒక కప్పు ఇచ్చేసారు రాయి తెచ్చా రైట్ కొబ్బరికాయ క్లాస్ గిన్నెలో వచ్చింది ఏ టిండు కాకింది కాకింది చూసిందా
చేత పట్టుకొని కొట్టు రాయి చేత ఓం అంటే అందరికి వచ్చిన లేడీస్ दो तीन कागज मोटे बेटा ऑप्शन तरी नैवेद्యం दिगर नो आती दिगर नो दुदी आम्ही पंडले కదా పండ్ల మీద మొత్తం నుంచి दिगर नो आती ఓం दिगर స్వాహం తత్ జికర్ ఇక్కడ थम ఓం భర్గో స్వాహం తత్ ఓం భర్గో స్వాహం తత్ సవితుర్వరేణ్యం భర్గో శ్రీమహేది యోగిన ప్రచోదయాత్ మహానైవేద్యం నారీకేళ కదలీఫల ధాత్రి ధానిమ్మ కాశ్మీర ఫలం నివేదయామి మంచి దండం పెట్టుకున్నా అయిపోయిన తర్వాత రెండింటి కరెక్ట్ నైవేద్యం నైవేద్యం ఓం దేవతా సుప్రియతో ప్రసన్నో వరదో భవతు ఓం వర్గో స్వాహ ఓం తత్సవితుర్వరేణ్యం వర్గో దేవस्य धीमहि धियो यो नः प्रचोदयात् एक कटर वो देवर पात से देख रहे देवर पात से देख बगड़ी खा ले नैवेद्यं निवेदयामि निवेदयामि पठितुम् आधे मान तार नमो महागणदेवताभ्यो नमः स्फुर्यतो सुप्रसन्नो वरदो भवतु हिरण्यपात्रं मधु गोपुण्यं ददाति मदव्योसानीति एकदा ब्रह्माण्डपहारते एकदान यजमाना आयुस्तेजो ददाति कल्याणाबुधगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलं मङ्गलं कौसलेन्द्राय महानीय गुणात्मने चक्रवर्तितनोजाय सार्वभौमाय मङ्गलं मङ्गलं वेदवेदान्तवेद्याय वेदश्यामलमूर्ते पुंसान्मोहनरूपाय पुण्यश्लोकाय मङ्गलम् ॐ महागणदेवताभ्यो नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते महागणदेवता कर्पूरमङ्गल दिव्य नीराज समर्पयामि नमस्करोमि अक्षिंता दिस्को रक्षति पानी जन्मान्तर्गतानि च तानि तानि प्रणश्यन्ति रक्षामदेवदे पापोऽहं पापकर्माणां पापात् पापापसम्भवात् त्रायमां कृपया देव शरणागतवत्सलान्यदा शरणास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षोगणाधिपा पुरसादर सादृश्या मनसा वचसा तथा पद्याङ्कराभ्याङ्करणाभ्यां प्रणामष्टाङ्गोचिते श्री महागणदेवताभ्यो नमः सर्वोपचार राजोपचार शक्त्योपचार भक्त्योपचार पूजान् समर्पण निर्णय कर दिया ले जय बोलो गणेश महाराज की अंदर
आंटी ले लो महागणपति प्रसादम महागणपति प्रसादम नामी शतमानं भवति शतायुष्यते आयुष्ये बाळा दिसते या वो ये व्यक्ति अरे ए भाई ओ भाई टैलेंटेड मानव कोठारी आवनी है लोगोनी का అందరికి ప్రసాదం వచ్చేసేది की गाड़ी लगानी है पास